सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमः श्लोकः। तुवत्समाधिविजये तु यः पुनर्मङ्क्षु मोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः। पदच्छेदः। त्वत्समाधिविजये तु यः पुनः मङ्क्षु मोक्षरसिकः क्रमेण वा योगवश्यम् अनिलं षडाश्रयैः उन्नयति अज सुषुम्नया शनैः। अन्वयः। हे अज, यः तु त्वत्समाधिविजये पुनः मङ्क्षु क्रमेण वा मोक्षरसिकः सः योगवश्यम् अनिलं षडाश्रयैः सुषुम्नया शनैः उन्नयति। ब्रह्मज्ञानानन्तरं प्रारब्धकर्मावसाने मुक्तिः इति कविना उक्तम्। समाधिविजयं प्राप्तानां योगिनां स्वच्छन्दः गतिविशेषः उच्यते त्वत्समाधि इत्यादिभिः अग्रिमसप्तभिः श्लोकैः। हे अज संबोधन पदमस्ति। जनन मरणादिरहित हे नित्यस्वरूप। जननपदस्य मरणादीनामपि उपलक्षणत्वात् अज इत्यस्य जननरहित इत्येव न जननमरणादिरहित इत्यपि अर्थः। जातस्य हि ध्रुवो मृत्युः खलु। यस्य जननं नास्ति तस्य मरणमपि नास्ति। अतः जननरहितः चेत् सः मरणरहितः अपि। यः तु त्वत्समाधिविजये, यः योगी त्वयि ईश्वरे ब्रह्मात्मनि समाधिः चित्ते एकाग्र्यं निर्विकल्पसमाधिः इत्यर्थः। तस्य विजये सिद्धौ यः निर्विकल्पसमाधिं प्राप्तवान् ब्रह्मात्मनि चित्ते एकाग्र्यं समाधिः। अत्र निर्विकल्पसमाधिः विवक्षितः। तस्य विजयः यथा गीताश्लोके यथा निवातस्थितस्य दीपस्य चलनं विना अनायासेन दीर्घकालम् अवस्थानं तथा परे ब्रह्मणि एव यः समाधिः तस्य समाधेः प्राप्तौ विजये इत्यर्थः। पुनः पश्चात् मङ्क्षु झटिति तत्क्षणं मङ्क्षु इति अव्ययं पदमस्ति। स्राग् झटिति अञ्जसा अह्नाय द्राक् मङ्क्षु सपति द्रुते इति अमरकोशे। मङ्क्षु मोक्षरसिकः, सद्यः मोक्षरसिकः। सः सद्यो मुक्त्याग्रही वा क्रमेण वा ऊर्ध्वलोकान् प्राप्य तत्रत्य सुखानि अनुभूय क्रममुक्त्या मङ्क्षु उत सः क्रममुक्त्याग्रही मोक्षरसिकः, मोक्षे अपवर्गे रसिकः, मोक्षतत्परः, मुमुक्षुः। यः तु त्वत्समाधिविजये पुनः मङ्क्षु मोक्षरसिकः वा क्रमेण मोक्षरसिकः वा भवतु सः यः सः सः इति अध्याहर्तव्यम्। पूर्वं यत् पदोपादानात् यः सद्यः वा क्रमेण वा मोक्षकामः सः योगवश्यम् अनिलं, योगेन वश्यं प्राणायामेन स्वाधीनीकृतं प्राणायामवशीकृतम् अनिलं, प्राणवायुं प्राणमारुतं प्राणायामेन वशीकृतम् अनिलम्। अत्र द्विविधः अपि कुर्यात्। सद्यो मुक्त्याः इच्छुः वा क्रममुक्त्याः इच्छुः वा भवतु सः योगवश्यम् अनिलम्। अनिलं षडाश्रयैः, षड्भिः आश्रयैः स्थानैः मूलाधार स्वाधिष्ठान मणिपूरक अनाहत विशुद्धि आज्ञानामभिः षड्भिः स्थानैः मूलाधारः स्वाधिष्ठानं मणिपूरम् अनाहतं विशुद्धिः आज्ञा एवं षट्चक्राणि सन्ति खलु। तद्वारा
सुषुम्नया सुषुम्ना नाडी द्वारा यथा च गीतं गीतायां सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्नि आधाय आत्मनः प्राणम् आस्थितो योगधारणाम् इति। सर्वद्वाराणि संयम्य इन्द्रियाणि सर्वाणि संयम्य सर्वेषां संयमनं कृत्वा हृदयपुण्डरीके मनसः निरोधं कृत्वा मनोवृत्तीनां सञ्चारं निरुध्य तत्र वशीकृतेन मनसा हृदयतः ऊर्ध्वगामिन्या नाड्या सुषुम्नया आत्मनः स्वस्य प्राणं प्राणानिलम् ऊर्ध्वम् आरुह्य मूर्धनि निधाय आस्थितः इति। तु सुषुम्नया शनैः मन्दम् उन्नयति ऊर्ध्वं नयति। कथं? स्वपार्ष्णिना गुदं सम्पीड्य क्रमेण ऊर्ध्वम् अधिरोपयति इत्यर्थः। उत्पूर्वात् णीञ्प्रापणे इत्यस्मात् लट्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम् उन्नयति। श्रीमद्भागवते द्वितीये स्कन्धे द्वितीय अध्याये उच्यते इत्थं मुनिस्तु उपरमेत् व्यवस्थितो विज्ञान दृग्वीर्य सुरन्धिताशयः स्वपार्ष्णिनापीड्य गुदं ततोऽनिलं स्थानेषु षट्सु उन्नमयेज्जितक्लमः इति। यः स्वर्गादि लोक सुखभोगान् अनुभवितुं यः न इच्छति सः ज्ञानेन पूर्वजन्मार्जितवासनानाम् उन्मूलनं कृत्वा परमोपरतिं प्राप्नोति। सः मुनिः स्वपार्ष्णिना गुदस्थानम् आपीड्य अपानवायोः गतिं निरुध्य ततः अनिलं वायुं षट्सु स्थानेषु मूलाधारतः उपरि उपरि षट्सु स्थानेषु मूलाधारतः मन्दं जितक्लमः सन् प्रयत्नं विना उन्नमयेत् उपरि उपरि नयेत्। अत्र अस्ति शनैः उन्नयति इति। अग्रे तत्र श्लोकः अस्ति भागवते नाभ्यां स्थितं हृद्यधिरोप्य तस्मादुदानगत्योरसि तं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत्। नाभ्यां स्थितं वायुं हृदि अधिरोप्य तस्मात् उदानगत्या उरसि तं नयेत् मुनिः। सः मनस्वी ततः धिया अनुसन्धाय शनकैः स्वतालुमूलम् अर्थात् विशुद्धिचक्रं नयेत् वायु। अग्रे किमिति अग्रिमश्लोक अध्ययन अवसरे पश्यामः। अस्तु। हे जननमरणरहित ब्रह्मात्मनि चित्तेकाग्ररूपस्य निर्विकल्पसमाधेः दीर्घकालम् अवस्थानेन झटिति वा ऊर्ध्वलोकान् प्राप्य तत्र सुखानि अनुभूय वा मोक्षतत्परः सः प्राणायामेन स्वाधीनीकृतं प्राणवायुं मूलाधारः स्वाधिष्ठानं मणिपुरम् अनाहतं विशुद्धिः आज्ञा नामभिः षड्भिः स्थानैः सुषुम्ना नाडी द्वारा स्वपार्ष्णिना गुदं सम्पीड्य मन्दम् ऊर्ध्वम् अधिरोपयति इति सारः। श्लोकः त्वत्समाधिविजये तु यः पुनर्मंक्षु मोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं। धन्यवादः।